अथैकसप्ततितमः सर्गः। पुरा राममहाबाहो महाबलपराक्रमम् रूपमासीन्ममाचिन्त्यम् त्रिषु लोकेषु विश्रुतम्। यथा सूर्यस्य सोमस्य शक्रस्य च यथा वपुः सोऽहम् रूपमिदम् कृत्वा लोकवित्रासनम् महत्। ऋषीन् वनगतान् रामत्रासयामि ततस्ततः। ततस्थूलशिरा नाम महर्षिः कोपितो मया स चिन्वन् विविधम् वन्यम् रूपेणानेन धर्षितः। तेनाहमुक्तः प्रेक्ष्यैवम् घोरशापाभिधायिना। एतदेवम् नृशंसन्ते रूपमस्तु विगर्हितम्। समयायाचितः क्रुद्धः शापस्यान्तो भवेदिति। अभिशापकृतस्येति तेनेदम् भाषितम् वचः। यदा छित्त्वा भुजौ रामस्त्वाम् दहेद्विजने वने तदा त्वम् प्राप्स्यसे रूपम् स्वमेव विपुलम् शुभम्। श्रिया विराजितम् पुत्रम् धनोस्त्वम् विद्धि लक्ष्मण। इन्द्रकोपादिदम् रूपम् प्राप्तमेवम् रणाजिरे। अहम् हि तपसोऽग्रेण पितामहमतोषयम्। दीर्घमायुः समे प्रादात् ततो माम् विभ्रमो स्पृशत्। दीर्घमायुर्मया प्राप्तम् किम् माम् शक्रः करिष्यति। इत्येवम् बुद्धिमास्थाय रणे शक्रमधर्षयम्। तस्य बाहुप्रमुक्तेन वज्रेण शतपर्वणा सक्थिनी च शिरश्चैव शरीरे सम्प्रवेशितम्। समयायाच्यमानः सन्नानयद्यमसादनम्। पितामहवचः सत्यम् तदस्त्विति ममाब्रवीत्। अनाहारः कथम् शक्तो भग्रसक्थिशिरोमुखः। वज्रेणाभिहतः कालम् सुदीर्घमपि जीवितुम्। स एव मुक्तः शक्रो मे बाहूयोजनमायतौ। तदा चास्यम् च मे कुक्षौ तीक्ष्णदंष्ट्रमकल्पयत्। सोऽहम् भुजाभ्याम् दीर्घाभ्याम् सङ्क्षिप्यास्मिन् वनेचरान्। सिंहद्वीपमृगव्याघ्रान् भक्षयामि समम् ततः। स तु मामब्रवीदिन्द्रो यदा रामः स लक्ष्मणः। छेत्स्यते समरे बाहू तदा स्वर्गम् गमिष्यसि। अनेन वपुषा तात वनेऽस्मिन् राजसत्तमा। यद्यत् पश्यामि सर्वस्य ग्रहणम् साधु रोचये। अवश्यम् ग्रहणम् रामो मन्येऽहम् समुपैष्यति। इमाम् बुद्धिम् पुरस्कृत्य देहन्यासकृतः श्रमः। सत्त्वम् रामोऽसि भद्रम् तेनाहमन्येन राघव। शक्यो हन्तुम् यथा तत्त्वमेव मुक्तम् महर्षिणा। अहम् हिमति साचिव्यम् करिष्यामि नरर्षभ। मित्रम् चैवोपदेक्ष्यामि युवाभ्याम् संस्कृतोऽग्निना। एवमुक्तस्तु धर्मात्मा दनुना तेन राघवः। इदम् जगादवचनम् लक्ष्मणस्य च पश्यतः। रावणेन हृता भार्या सीता मम यशस्विनी। निष्क्रान्तस्य जनस्थानात् सह भ्रात्रा यथा सुखम्। नाम मात्रम् तु जानामि न रूपम् तस्य रक्षसः। निवासम् वा प्रभावम् वा वयम् तस्य न विद्महे। शोकार्तानामनाथानामेवम् विपरिधावताम्। कारुण्यम् सदृशम् कर्तुमुपकारेण वर्तत। काष्ठान्यानीय भग्नानि काले शुष्काणि कुञ्जरैः। धक्ष्यामस्त्वाम् वयम् वीरश्वभ्रे महति कल्पते। सत्त्वम् सीताम् समाचक्ष्व येन वा यत्र वा हृता। कुरु कल्याणमत्यर्थम् यदि जानासि तत्त्वतः। एवमुक्तस्तु रामेण वाक्यम् धनुरनुत्तमम्। प्रोवाच कुशलो वक्ता वक्तारमपि राघवम्। दिव्यमस्ति न मे ज्ञानम् नाभिजानामि मैथिलीम्। यस्ताम् वक्ष्यति तम् वक्ष्ये दग्धः स्वम् रूपमास्थितः। योऽभिजानाति तद्रक्षस्तद्वक्ष्ये राम तत्परम्। अदग्धस्य हि विज्ञातुम् शक्तिरस्ति न मे प्रभो। राक्षसम् तु महावीर्यम् सीता येन हृता तव। विज्ञानम् हि महद्भ्रष्टम् शापदोषेण राघव। स्वकृतेन मया प्राप्तम् रूपम् लोकविगर्हितम्। किम् तु यावन्न यात्यस्तम् सविता श्रान्तवाहनः। तावन्मामवटे क्षिप्त्वा दह राम यथाविधि।
दग्धस्त्वयाहमवटे न्यायेन रघुनन्दन वक्ष्यामि तम् महावीर यस्तम् वेत्स्यति राक्षसम् तेन सख्यम् च कर्तव्यम् न्याय्यवृत्तेन राघव कल्पयिष्यति ते वीरसाहाय्यम् लघुविक्रम न हि तस्यास्य विज्ञातम् त्रिषु लोकेषु राघव सर्वान् परिवृतो लोकान् पुरा वै कारणान्तरे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 170तमः सर्गः।